नमो नमः। दशमी कक्षायाः मणिका इति पाठ्यपुस्तकस्य अष्टम पाठस्य द्वितीय भागस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयम् अष्टम पाठस्य पञ्चमं श्लोकं पठामः। यत् प्रोक्तं येन केनापि तस्य तत्त्वार्थ निर्णयः कर्तुं शक्यो भवेद्येन स विवेक इतीरितः। अधुना अस्य श्लोकस्य पदच्छेदं कुर्मः। यत् प्रोक्तं येन केन अपि तस्य तत्त्व अर्थ निर्णयः कर्तुं शक्यः भवेत् येन सः विवेकः इति ईरितः। अधुना अस्य श्लोकस्य अन्वयं कुर्मः। येन केन अपि यत् प्रोक्तं तस्य तत्त्वार्थ निर्णयः येन कर्तुं शक्यः भवेत् सः विवेकः इति ईरितः। अधुना अस्य श्लोकस्य भावग्रहणं कुर्मः। विवेकः इत्यनेन कः अभिप्रायः? अस्मिन् सन्दर्भे कथ्यते, यः अपि उक्तानां विभिन्नकथनानाम् अर्थं विश्लेषणं वा यस्याः शक्त्याः साहाय्येन सम्यक् रूपेण स्पष्टीकर्तुं समर्थः भवति, सा एव शक्तिः विवेकः इति कथ्यते। अधुना अस्य आङ्ग्लार्थं पश्यामः। The mark of wisdom is to discern the correct meaning of the spoken words, irrespective of who utters. इदानीं पदपरिचयं शब्दार्थाञ्च पश्यामः। येन इत्यत्र यद् इति दकारान्त सर्वनाम पुंलिङ्ग शब्दः, तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् येन अपि मानवेन। केन इत्यत्र किम् इति मकारान्त सर्वनाम पुंलिङ्ग शब्दः, तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् केनापि मानवेन। यत् इत्यत्र यद् इति दकारान्त नपुंसकलिङ्ग सर्वनाम शब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वचनम् अथवा वाक्यम्। प्रोक्तम् इत्यत्र प्र उपसर्गः वच् धातुः, क्त प्रत्ययः, नपुंसकलिङ्ग शब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कथितम्। तस्य इत्यत्र तद् इति दकारान्त नपुंसकलिङ्ग सर्वनाम शब्दः, षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् वचनस्य अथवा वाक्यस्य। तत्त्वार्थनिर्णयः इत्यत्र तत्त्वार्थनिर्णय इति अकारान्त पुंलिङ्ग शब्दः, प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् वास्तविकः अर्थः। येन इत्यत्र यद् इति दकारान्त सर्वनाम पुंलिङ्ग शब्दः, तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् येन माध्यमेन। कर्तुम् इत्यत्र क्रि धातुः तुमुन् प्रत्ययः अस्ति, अर्थात् करणार्थम्। शक्यः इत्यत्र शक्य इति अकारान्त पुंलिङ्ग शब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् समर्थः, शक्यते वा। भवेत् इत्यत्र भूधातुः विधिलिङ्लकारः, प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् जायेत। सः इत्यत्र तद् इति दकारान्त सर्वनाम पुंलिङ्ग शब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् बुद्धिविशेषः। विवेकः इत्यत्र विवेक इति अकारान्त पुंलिङ्ग शब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् सद् असद् विवेचिनी बुद्धिः। विवेकः। ईरितः इत्यत्र ईर् धातुः, क्त प्रत्ययः, पुंलिङ्ग शब्दः, प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् कथितः। अधुना प्रश्नोत्तरमाध्यमेन श्लोकस्य भावम् अवगच्छामः। ईरितः अर्थात् कथितः। कः कथितः? विवेकः कथितः।
कः विवेकः कथ्यते? यः तत्त्वार्थनिर्णयं कर्तुं शक्यः सः विवेकः कथ्यते। तत्त्वार्थनिर्णयः इति पदस्य कः अर्थः भवति? तत्त्वार्थनिर्णयः इति पदस्य अर्थः वास्तविक अर्थस्य निर्णयः इति अस्ति। तत्त्वार्थनिर्णयः कुत्र कर्तव्यः? येन केनापि यत् किमपि प्रोक्तं तेषु वचनेषु तत्त्वार्थनिर्णयः कर्तव्यः। अधुना अग्रिमं श्लोकं पठामः। वाक्पटुर्धैर्यवान् मन्त्री सभायामप्यकातरः स केनापि प्रकारेण परैर्न परिभूयते। अधुना अस्य श्लोकस्य पदच्छेदं कुर्मः। वाक्पटुः धैर्यवान् मन्त्री सभायाम् अपि अकातरः सः केनापि प्रकारेण परैः न परिभूयते। अधुना अस्य श्लोकस्य अन्वयं कुर्मः। यः मन्त्री वाक्पटुः धैर्यवान् सभायाम् अपि अकातरः अस्ति सः परैः केन अपि प्रकारेण न परिभूयते। अधुना अस्य श्लोकस्य भावग्रहणं कुर्मः। यः विषयस्य मन्थनं करोति भाषाप्रयोगे दक्षः भवति सर्वदा धैर्यं धारयति सभायां कदापि हतोत्साहः न भवति सः देशहितार्थं सदैव निर्भयरूपेण निर्णयान् स्वीकरोति अन्येषां जनानां प्रभावे अथवा अन्येषां जनानां द्वारा पराजितः न भवति। अधुना अस्य आङ्ग्लार्थं पश्यामः। A minister who is a gifted speaker, courageous, untiring in his work, shall not be conquered in any way by others. Adhuna padaparichayam shabdarthancha pashyamaha. Mantri ityatra mantrin iti nakarant pumlinga shabdah prathama vibhaktih ekavachanam asti. Arthat pramukha paramarshakah अथवा मनस्वी। वाक्पटुः इत्यत्र वाक्पटु इति उकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् सम्भाषणकुशलः इत्यर्थः अस्ति। धैर्यवान् इत्यत्र धैर्यवत् इति तकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् धैर्यशीलः। सभायाम् इत्यत्र सभा इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति अर्थात् परिषदि। अपि इत्यत्र अव्ययपदम् अस्ति अर्थात् पुनः च। अकातरः इत्यत्र अकातर इति अकारान्तपुंलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् उत्साही। सः इत्यत्र तद् इति दकारान्त सर्वनाम पुंलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् मानवः। परैः इत्यत्र पर इति अकारान्त पुंलिङ्ग शब्दः तृतीया विभक्तिः एकवचनम् अस्ति अर्थात् अन्यजनैः। केन इत्यत्र किम् इति मकारान्त पुंलिङ्ग शब्दः तृतीया विभक्तिः एकवचनम् अस्ति अर्थात् मानवेन। प्रकारेण इत्यत्र प्रकार इति अकारान्त पुंलिङ्ग शब्दः तृतीया विभक्तिः एकवचनं वर्तते अर्थात् माध्यमेन। न इत्यत्र न इति अव्ययपदम् अस्ति अर्थात् नैव। परिभूयते इत्यत्र परि उपसर्गपूर्वकं भूधातुः कर्मणि लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति अर्थात् पराजितः अथवा अपमानितः। अधुना प्रश्नोत्तरमाध्यमेन श्लोकस्य भावम् अवगच्छामः। परिभूयते अर्थात् अपमानितः क्रियते। कः न परिभूयते? मन्त्री न परिभूयते। कीदृशः मन्त्री न परिभूयते? वाक्पटुः मन्त्री न परिभूयते।
कीदृशः वाक्पटुः मन्त्री न परिभूयते? धैर्यवान् वाक्पटुः मन्त्री न परिभूयते। कीदृशः धैर्यवान् वाक्पटुः मन्त्री न परिभूयते? कातरः धैर्यवान् वाक्पटुः च मन्त्री न परिभूयते। अकातरः धैर्यवान् वाक्पटुः च मन्त्री कुत्र न परिभूयते? अकातरः धैर्यवान् वाक्पटुः च मन्त्री सभायां न परिभूयते। अकातरः धैर्यवान् वाक्पटुः च मन्त्री सभायां कथं न परिभूयते? अकातरः धैर्यवान् वाक्पटुः च मन्त्री सभायां केन अपि प्रकारेण न परिभूयते? अकातरः धैर्यवान् वाक्पटुः च मन्त्री सभायां कैः केन अपि प्रकारेण न परिभूयते? अकातरः धैर्यवान् वाक्पटुः च मन्त्री सभायाम् अन्यजनैः केन अपि प्रकारेण न परिभूयते। अधुना वयम् अग्रिमं श्लोकं पठामः। य इच्छत्यात्मनः श्रेयः प्रभूतानि सुखानि च न कुर्यादहितं कर्म सपरेभ्यः कदापि च। अधुना अस्य श्लोकस्य पदच्छेदं पश्यामः। यः इच्छति आत्मनः श्रेयः प्रभूतानि सुखानि च न कुर्यात् अहितं कर्म सः परेभ्यः कदा अपि च। अधुना अस्य श्लोकस्य अन्वयं पश्यामः। यः आत्मनः श्रेयः प्रभूतानि सुखानि च इच्छति सः परेभ्यः अहितं कर्म कदापि न कुर्यात्। अधुना अस्य श्लोकस्य भावार्थं पश्यामः। यः मानवः स्वकीयं कल्याणम् अधिकं च सुखम् इच्छति सः कदापि अन्येषां जनानां कृते अकल्याणकरं कर्म न कुर्यात्, अपितु सर्वदा कल्याणकरं कर्म कुर्यात्। अधुना अस्य आङ्ग्लार्थं पश्यामः। Sorrow is only to those who cause pain to others. So, if one wants prosperity, limitless happiness for oneself, then he or she shall desist from causing harm to others. इदानीं पदपरिचयं शब्दार्थान् च पश्यामः। यः इत्यत्र यद् इति दकारान्त पुंलिंग सर्वनाम शब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् यः मानवः। आत्मनः इत्यत्र आत्मन् इति नकारान्त पुंलिंग शब्दः, षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् स्वस्य। श्रेयः इत्यत्र श्रेयस् इति सकारान्त नपुंसकलिंग शब्दः, द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कल्याणम्। प्रभूतानि इत्यत्र प्रभूत इति अकारान्त नपुंसकलिंग शब्दः, द्वितीया विभक्तिः बहुवचनम् अस्ति, अर्थात् अत्यधिकानि। सुखानि इत्यत्र सुख इति अकारान्त नपुंसकलिंग शब्दः, द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् ऐश्वर्य धनधान्यादीनि इत्यर्थः। इच्छति इत्यत्र इश् धातुः लट् लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् वाञ्छति। सः इत्यत्र तद् इति दकारान्त पुंलिंग सर्वनाम शब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् सः मानवः। परेभ्यः इत्यत्र पर इति अकारान्त पुंलिंग शब्दः, पञ्चमी विभक्तिः बहुवचनं वर्तते, अर्थात् अन्यजनेभ्यः। अहितम् इत्यत्र अहित इति अकारान्त नपुंसकलिंग शब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् न हितम् अथवा अकल्याणकरम्। कर्म इत्यत्र कर्मन् इति नकारान्त नपुंसकलिंग शब्दः, द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कार्यम्। कदापि इत्यत्र कदा अपि
इति विच्छेदः भवति अर्थात् कस्मिन् अपि काले न इति अव्ययपदम् अस्ति अर्थात् मा अथवा नैव कुर्यात् इत्यत्र क्रि धातुः विधिलिङ् लकारः प्रथमपुरुषः एकवचनम् अस्ति अर्थात् सम्पादयेत् अधुना प्रश्नोत्तरमाध्यमेन श्लोकस्य भावम् अवगच्छामः इच्छति अर्थात् इच्छां करोति कः इच्छति मनुष्यः इच्छति मनुष्यः किम् इच्छति मनुष्यः कल्याणं सुखानि च इच्छति मनुष्यः कस्य कल्याणं सुखानि च इच्छति मनुष्यः आत्मनः कल्याणं सुखानि च इच्छति मनुष्यः कति सुखानि इच्छति मनुष्यः प्रभूतानि सुखानि इच्छति यः मनुष्यः स्वकल्याणं सुखानि च इच्छति सः किं न कुर्यात् यः मनुष्यः स्वकल्याणं सुखानि च इच्छति सः अहितकरं कर्म न कुर्यात् सः केभ्यः अहितकरं कर्म न कुर्यात् सः परेभ्यः अहितकरं कर्म न कुर्यात् सः परेभ्यः अहितकरं कर्म कदा न कुर्यात् सः परेभ्यः अहितकरं कर्म कदापि न कुर्यात् अधुना वयम् अग्रिमं श्लोकं पठामः आचारः प्रथमो धर्मः इत्येतद् विदुषां वचः तस्माद् रक्षेत् सदाचारं प्राणेभ्योऽपि विशेषतः अधुना अस्य श्लोकस्य पदच्छेदं पश्यामः आचारः प्रथमः धर्मः इति एतत् विदुषां वचः तस्माद् रक्षेत् सदाचारं प्राणेभ्यः अपि विशेषतः अधुना अस्य श्लोकस्य अन्वयं पश्यामः आचारः प्रथमः धर्मः इति एतत् विदुषां वचः तस्माद् प्राणेभ्यः अपि सदाचारं विशेषतः रक्षेत् अधुना अस्य श्लोकस्य भावार्थं पश्यामः आचारः अर्थात् सद्व्यवहारः मनुष्यस्य प्रमुखः धर्मः अस्ति एषः श्रेष्ठजनानां जीवनसन्देशः अस्ति अतः सदाचारस्य रक्षणं प्राणेभ्यः अपि अधिकतया करणीयम् अधुना अस्य आङ्ग्लार्थं पश्यामः Propriety of conduct leads to eminence. Hence, it is preserved even at the cost of one's life. Idaniyam pada parichayam shabdarthan cha pashyamaha. Acharaha ityatra achara iti akarant pumlinga shabdaha prathama vibhakti ekavachanam asti. Arthat sadvyavaharaha prathamaha ityatra प्रथम इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् प्रमुखः धर्मः इत्यत्र धर्म इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् कर्तव्यम् विदुषाम् इत्यत्र विद्वस् इति सकारान्त पुंलिङ्ग शब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति अर्थात् विद्वज्जनानाम् वचः इत्यत्र वचस् इति सकारान्त नपुंसकलिङ्ग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् वचनम् तस्माद् इत्यत्र तद् इति दकारान्त नपुंसकलिङ्ग सर्वनाम शब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति अर्थात् अतः प्राणेभ्यः इत्यत्र प्राण इति अकारान्त पुंलिङ्ग शब्दः पञ्चमी विभक्तिः बहुवचनम् अस्ति अर्थात् प्राणान् त्यक्त्वा अपि इत्यर्थः सदाचारम् इत्यत्र सदाचार इति अकारान्त पुंलिङ्ग शब्दः द्वितीया विभक्तिः एकवचनम् अस्ति अर्थात् सदाचरणम् विशेषतः इत्यत्र विशेषशब्दः तसिल् प्रत्ययः वर्तते अर्थात् विशेषरूपेण रक्षेत् इत्यत्र रक्ष धातुः विधिलिङ् लकारः प्रथमपुरुषः
एकवचनम् अस्ति, अर्थात् रक्षणं कुर्यात् अथवा रक्षणीयम्। अधुना प्रश्नोत्तरमाध्यमेन श्लोकस्य भावम् अवगच्छामः। विदुषां वचः किम् अस्ति? आचारः प्रथमः धर्मः इति विदुषां वचः अस्ति। मनुष्यस्य प्रथमः धर्मः कः अस्ति? मनुष्यस्य प्रथमः धर्मः सदाचारः अस्ति। मनुष्यः केषां रक्षणं सर्वस्मात् अधिकं करोति? मनुष्यः प्राणानां रक्षणं सर्वस्मात् अधिकं करोति। मनुष्यः प्राणेभ्यः अपि अधिकं कस्य रक्षां विशेषतः कुर्यात्? मनुष्यः प्राणेभ्यः अपि अधिकं सदाचारस्य रक्षां विशेषतः कुर्यात्। अस्माभिः प्राणेभ्यः अपि अधिकं सदाचारस्य रक्षा किमर्थं कर्तव्या? अस्माभिः प्राणेभ्यः अपि अधिकं सदाचारस्य रक्षा कर्तव्या, यतः सदाचारः एव अस्माकं प्रथमः धर्मः अस्ति। मित्राणि, एतावता वयं तिरुक्कुरल् सूक्तिसौरभम् इति पाठस्य द्वितीयभागस्य अनुशिक्षणे सदाचारः, विवेकः, व्यवहारकुशलता, विद्वांसः च इत्यादीनां विषये पठितवन्तः। अग्रिमपाठस्य अनुशिक्षणे पुनः मिलामः। धन्यवादः।